नमः सर्वेभ्यः सर्वाभ्यश्च। अहं किञ्चित् वैराग्योपरि वक्तुकामः। विगतः रागः वैराग्य, तस्य भावं वैराग्यम्। रागः नाम आसक्तिः, आसक्ति नाम मनसः दर्शनं प्रति आकर्षणं, मनसः शब्दं प्रति आकर्षणं, मनसः घ्राणं प्रति आकर्षणं, मनसः स्वादं प्रति आकर्षणं, मनसः स्पर्शं प्रति आकर्षणं। सर्वाणि आकर्षणानि पञ्चविधानि। मनः पञ्चसु विषयेषु रमन्ते। मनः पञ्चभ्यः विषयेभ्यः आत्मानं नियन्त्रयितुं न शक्नोति। तदा एव रागः कथ्यते। नीतिं परित्यज्य यदा मनः अनितिं प्रति गच्छति, सा अवस्था आसक्तिः कथ्यते। सङ्गः कथ्यते, सक्तः कथ्यते। यदा मनः इन्द्रियाणां विषयेभ्यः निवृत्तं भवति, तादृशी अवस्था वैराग्यावस्था कथ्यते। वैराग्यावस्था एव सर्वोत्तमा अस्ति। वैराग्यावस्थायै केवलम् अमृतवचनस्य श्रवणेन पठनेन एव न भवति वैराग्यं। वैराग्यार्थं ज्ञानम्, ईश्वरविषयकं ज्ञानम् आवश्यकं। लब्धस्य ज्ञानस्य व्यावहारिकजीवने प्रयोगस्य आवश्यकम्। प्रयोगः वारं वारं करणीयं। प्रयोगः अभ्यासितव्यम्। अभ्यासेन ज्ञानं दृढं भवति, मनः स्थिरं भवति, बुद्धिः स्थिरा भवति, बुद्धिः दृढा भवति, परमात्मनि बुद्धिः सम्पूर्णरूपेण परिनिष्ठिता भवति। तदा अन्यत्र मनः बुद्धिः च न धावतः। यथा दृशस्य मनुष्यस्य प्रशान्तात्मनस्य स्थिरबुद्धेः मनुष्यस्य कृते वैराग्यं सम्भवति। यदा मनुष्यस्य मनसि वैराग्यं सम्भवति, तदा यदा स वैराग्यरागरसिको भवति। वैराग्यं प्रति यदा तस्य मनसि आसक्तिः जायते, यदा स वैराग्यानन्दे एव रमन्ते, ब्रह्मानन्दे एव रमन्ते, तदा तस्य भक्ति एव परमात्मनि परिनिष्ठिता भवति। तदा एव ईश्वरानुभूतिः, दिव्यानन्दः सञ्जायते मनसि। आनन्दमयी लोके स विचरति। वैराग्यमेव आनन्दमयं लोकं प्राप्तुं साधनस्वरूपं। बहु कष्टकरम् अस्ति अयं मार्गः। एतदर्थं भगवतः चिन्तनं, मननं, निधिध्यासनं सर्वमेव कर्तव्यं। न तु एव वाचा वक्तुं शक्यते, परन्तु एकस्य साधकरूपेण तस्य निरन्तरं कर्तव्यं वर्तितव्यं। येन वैराग्यं कदापि मनुष्यात् स्त्रियः वा पृथक् न भविष्यति। यदा सर्वे सर्वः च वैराग्यरागरसिकाः भविष्यन्ति, तदा ब्रह्मणः मार्ग उन्मुक्तं भविष्यति। अन्ततो गत्वा ब्रह्मानन्दं प्राप्स्यते इति भावः। बहु समीचीनः विषयः भवद्भिः उद्घोषितः। अस्य सूतं तु अहं न जानामि। भगवत्पुराणम् इति भवता ह्यः कथितं, तस्य पूर्णतः व्याख्यानं कश्चित् करिष्यति। यदि तर्हि मनसि महानन्दः भविष्यति। नमो नमः।
नमो नमः सर्वेषां कृते शुभासंसः सुदिवसः।